ओम श्री गुरुभ्यो नमः हरि ओम। ओम श्री गुरुभ्यो नमः हरि ओम। ओम श्री गुरुभ्यो नमः हरि ओम। तन्मदो वेणुम् उधिरयन् तन्मनो वेणुम् उधिरयन् तन्मनो वेणुम् रुदिरयन् कृता गोपी ग्रनधभि स्वयेषा बल अनिवृता स्वयेषा बल अनिवृता पशु पुरक्षय पसवम् अविसत् विहरतु कामा पसरन् पशुम् अविसत् विहरत कामा कुसुम कुसुमाकरं वनं श्रीकृष्ण परब्रह्मणे नमः। हरि ओम। तन्मनो वेणुं रुदिरयन् वृतो तन्माधवो वेणुं रुदिरयन् वृतो तन्माधवं वेणुं रुदिरयन् वृतो गोपागन्धभि स्वयास भला अनिवता गोपागन्धभि स्वयास भला अनिव्रता पशुन् पुरक्षय पसवम् अविसत् विहरुत् काम कुसुम कुसुमाकरं वनं దీని తాలూకు అర్థం తెలుసుకో. Though desiring to enjoy pastimes, Lord Madhava sounding his flute, surrounded by cowherd boys who were chanting his glory, and accompanied by Lord Balarama, kept the ghosts before him and entered the Vrindavana forest, which was full of flowers and rich with nourishment for the animals. Vihayat kama kusumaakaram vanam अविसत् विहयत् कामकुसुमाकरं वनं श्रीकृष्ण परब्रह्मणे नमः। हरि ओम।